Hello, hi to everyone. I welcome you all to my channel Mantro. Today I am here with Durga Shuktam, Durga Mantra for inner peace. So let's start. जातवेदसे सुनवामसो ममराते यतो नितः दिवेतः स नः पर्षदति दुर्गानि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोजनीं कर्मफलेषु जुष्टां दुर्गां देवीकुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा पोश्च पृथिवी बहुला न उर्वे पवा तोकायतनयाय शम्योः विश्वानि नो दुर्गः जातवेदः सिन्धुं न नावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूना पृतनाजितकं सहमानमुग्रमग्निकं हुवेम परमस्ततस्तात् स नः पर्षदति दुर्गानि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि गमीट्यो अध्वरेषु सनाचहो दानव्यच्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमाय च स्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोकैः मातयन्ताम् ॐ कार्त्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः. If you have liked this video, please do subscribe and turn on the notification